स्वधास्तोत्रम्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नर मुच्यते सर्वपापेभ्यं वाजपेयं फलं लभेत्। स्वधा स्वधा स्वधेत्वं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य। श्राद्धकाले स्वधास्तोत्रं यक्षुणोति समाहितं लभ्येच्छाद्वशतान्नाच्च पुण्यमेवेन संशय। स्वधा स्वधा स्वधोयत्वं स्त्रीसन्ध्यं च पठेन्नरं प्रिया विनीतां स लभेत् साध्वीपुत्र गुणान्वितं पितृणा प्राणतुल्या त्वं द्विजजीवनस्वरूपिणी। श्राद्धाधिष्ठातृपितृदेवी च श्राद्धादिना फलप्रदां बहिर्गच्छ मनन्मंस पितॄणा तुष्टिहेतवे। समप्रीतिये द्विजातीनां गृहिणा वृद्धिहेतवे। नित्यां त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्थितोर्भाव सृष्टो च प्रलये त्वम्। ॐ स्वस्तिश्च नमः। स्वाहा स्वधा त्वं दक्षिणां तथा निरूपिता चतुर्वेदे षष्ठपृष्ठस्ताक्षं कर्मिणां पुरासिस्त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतोनेन्य स्वधा स्मृताम्। इत्येवमुक्ता स ब्राह्मा ब्रह्मलोके च संसदि तत्स्थोऽस्य सहसा सद्यं स्वधा साविर्भुवमहं। तदा पितृभ्य प्रतिदेतो तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरक्ष प्रहर्षिता। स्वधास्तोत्रमिदं पुण्यं यक्षुणोति समाहितं सस्नाप्तं सर्वतीर्थेषु वेदपाठं फलं लभेत्।